ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान्
तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्त्यवीर्यार्जुनो नमः। राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते।